ओम अस्वस्ति किलकस्तुत्रम् अयमारम्भः ओम अस्वस्ति किलकमंत्रस्य शिवारुषिः अनुष्टुप छंदः श्री महासरस्वती देवता श्री जगदम्बा प्रीत्यर्थम् सप्तसती पाठं गत्वा जपे विनियोगः ओम नमः चंडिकायै मार्कण्ड्य उवाच ओम विशुद्ध ज्ञान देहाय त्रिवेदी दिव्य चक्षुषे श्रेय प्राप्ति निमित्ताय नमः सोमार्धधारिणे ओम सर्वमेतद विजानीयान् मंत्राणामभिकीलकम् सोऽपि क्षेममवाप्नोति सततम् जप्य तत्परः ओम सिद्धान्तोचाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतं देवी स्तुत्रमात्रेण सिद्ध्यति ओम न मंत्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जपेन सिद्ध्येत सर्वमुच्चाटनादिकम् समग्राण्यपि सिद्ध्यन्ति लोका शङ्कामिमंहरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम् ॐ स्तोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकारसः समाप्तिर्न च पुण्यस्य तं यथावनियन्त्रणाम् ॐ सोऽपि क्षेममवाप्नोति सर्वमेव न संशयः कृष्णायां वा चतुर्दश्यामष्टम्यां वा समाहितः ॐ ददाति प्रतिगृह्णाति नन्याथैषा प्रसीदते इत्थं रूपेण कीलेन महादेवेन कीलितम् ॐ जो निष्केलां विधायिनां नित्यं जपति संकुटां स सिद्ध स गणसोऽपि गंधर्वो जायते नरः ॐ न चैवाप्रकाशस्तस्य भयं क्वापि हजायते नापमृत्यो वसं जाति मृतो मोक्षमवाप्नुयात् ॐ जन्त्वा प्रारभ्य कुर्वेत न कुर्वाणो विनश्यति ततो ज्ञातैव सम्पन्नमिदं प्रारभ्यते बुधैः ॐ सौभाग्यादे च यत् किञ्चित् दृश्यते ललनाजने तत् सर्वं तत्प्रसादेन तेन जप्यमिदं शुभम् ॐ सन्नैस्तो जप्यमानेऽस्मि स्तोत्रे सम्पत्ति रोचकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्याञ्जत्प्रसादेन सौभाग्यारोग्यसम्पदा शत्रुहानि परो मोक्ष स्तूयते सा न किं
जनैहि स्तुयते सान किं जनैहि ओमथ श्री किलकस्तोत्रम् परिपूर्णम् अस्तु।